इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि। इंद्रियाणां हि चरतां यत् मनः अनुविधीयते तत् अस्य हरति प्रज्ञां वायुः नावम् इव अंभसि। इन्द्रियाणां हि चरताम् यन्मनोनुविधीयते तदस्य हरतिः प्रज्ञाम् वायुर्नावमिवाम्भसि। इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरतिः प्रज्ञां वायुर्नावमिवाम्भसि। इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरतिः प्रज्ञां वायुर्नावमिवाम्भसि। इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरतिः प्रज्ञां वायुर्नावमिवाम्भसि।